अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः फ्रांस् राष्ट्रपतेः इमानुएल् मैक्रोन् इत्यस्य च अद्य मुम्बै महानगरे भवेत् मेलनम्। भारत फ्रांस् देशयोः रणनीतिकसहभागितायां जातां प्रगतिं समेत्य अनेकेषु महत्त्वपूर्णविषयेषु भवेत् विचारः। इंडिया एआई इम्पैक्ट शिखर सम्मेलनस्य द्वितीयं दिनमद्य विश्वस्य नीतिनिर्मातारः, उद्योगजगतः प्रतिनिधयः, शोधकर्तारः, प्रविधिविशेषज्ञाः च एकत्रीभूय कुर्वन्ति वैश्विकमन्थनम्। बांग्लादेशे तारिक रहमान इत्यस्य शपथसमारोहः अद्य। देशस्य नूतन प्रधानमन्त्रिरूपेण स्वीकुर्यात् असौ शपथवचनं। भारतपरतया लोकसभाध्यक्षः ओम बिडला इत्यसौ भवेत् कार्यक्रमे सम्मिलितः। अद्य प्रभृति समारभन्ते केन्द्रीय माध्यमिक शिक्षा परिषदः 10वी-12वी कक्षयोः परीक्षाः। देशस्य 15,000 परीक्षाकेन्द्रेषु 46 लक्षाधिकाः छात्राः लिखेयुः परीक्षाम्। रोमाञ्चयुता समभवत् T20 वर्ल्ड कप इत्याख्या प्रतियोगिता। जिम्बाब्वे दलस्य पार्श्वे इतिहासरचनस्य अस्ति अवसरः। ऑस्ट्रेलिया दलं पराजित्य अद्य आयरलैंड दलेन सह भवेत् स्पर्धा। प्रथमवारं सुपर 8 इत्येतस्मिन् वर्गं यावत् प्राप्तुं शक्नोति जिम्बाब्वे दलम्। सम्प्रति च वार्ताः विस्तृतीकृताः। फ्रांस् देशस्य राष्ट्रपतिः इमानुएल् मैक्रोन् इत्यसौ भारतस्य 3-दिवसीयायाम् आधिकारिकयात्रायाम् अस्ति। मुम्बै विमानपत्तने फ्रांस् राष्ट्रपतेः स्वागतं महाराष्ट्रस्य राज्यपालः आचार्य देवव्रतः, मुख्यमन्त्री देवेन्द्र फडणवीसः इत्यसौ अथ मन्त्रिमण्डलस्य वरिष्ठसहयोगिनः कृतवन्तः। फ्रांस् देशस्य राष्ट्रपतिः अद्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिल्य भारत फ्रांस् देशयोः रणनीतिकसहभागितायाः समीक्षां कुर्यात्। सहैव क्षेत्रीयेषु वैश्विकप्रकरणेषु च उभयोः चर्चा जायेत। एतेन सहैव नेतारौ भारत फ्रांस् देशयोः नवाचारवर्षमपि उद्घाटयेताम्। फ्रांस् राष्ट्रपतिः इमानुएल् मैक्रोन् इत्यसौ एआई इम्पैक्ट समिट इत्येतस्मिन् आयोजने अपि सहभागितां कुर्यात् इति। प्रविधिपरं नवयुगं प्रति वर्धमानं भारतं कृत्रिमबुद्धिमत्ता क्षेत्रे नूतनम् अध्यायं रचयति। प्रधानमन्त्री नरेन्द्र मोदी इंडिया एआई इम्पैक्ट समिट इत्येतेन आयोजनेन सम्बद्धायाः भव्यप्रदर्शिन्याः उद्घाटनं कृत्वा वैश्विकमञ्चे भारतस्य आङ्किकीयशक्तेः परिचयं कारितवान्। भारतमण्डपम् इत्यत्र प्रवर्तमानं विशिष्टायोजनमेतत् नवाचार युवप्रतिभान्ताराष्ट्रियसहयोगानाम् अद्भुतसङ्गमरूपमस्ति। कृत्रिमबुद्धिमत्ता प्रविधिना भविष्यवर्ति सम्भावनाभ्यः एतत् मञ्चं भारतस्य वर्धमानं नेतृत्वं सशक्तं कुरुते। इंडिया एआई इम्पैक्ट समिट इत्येतस्य प्रथमे दिने विश्वस्य नीतिनिर्मातारः, उद्योगजगतः प्रतिनिधयः, शोधकर्तारः, प्रविधिविशेषज्ञाः च एकत्रिताः अभवन्। सर्वजनहिताय सर्वजनसुखाय इति भावं मनसि निधाय सम्मेलनस्य लक्ष्यं कृत्रिमबुद्धिमत्ताद्वारा समावेशि वैश्विकप्रगतिदिशि अग्रे वर्धनपरमस्ति। एतत् शिखरसम्मेलनं मानवकेन्द्रितविकासं प्रति, प्रविधिम् अथ वैश्विकसहयोगं प्रति भारतस्य दृढां प्रतिबद्धतां दर्शयति इति। नवदिल्ल्याम् आयोज्यमानस्य एआई इम्पैक्ट समिट 2026 इत्येतस्य एकस्मिन् सत्रे केन्द्रीयमन्त्री अश्विनी वैष्णवः देशस्य क्रिएटर इकोनॉमी इत्येतस्य प्रगतिं भृशं प्रशंसितवान्। असौ उक्तवान् यत् भारतस्य तीव्रगत्या उदीयमाना क्रिएटर अर्थव्यवस्था देशं दृढतया आङ्किकीयसंरचनाक्षेत्रे अपि प्रतिष्ठितं करोति इति। We as a country believe in the creators, the value that the creators have brought in either through their content or through their different ways of expressing themselves, different ways of telling the story.
In fact, that is one of the reasons our country hosts a large number of global capability centers. If the creators get a chance to deploy their skills, protect their copyrights, protect the fruits of their creative energy, then the growth between today and tomorrow will be very high. सेनाध्यक्षः जनरल पदासीनः उपेन्द्र द्विवेदीवर्यः चतुर्दिवसीय यात्रायाम् ऑस्ट्रेलिया देशं गतः अस्ति। रक्षामन्त्रालयेन विज्ञापितं यत् एतस्याः यात्रायाः उद्देश्यं भारत ऑस्ट्रेलिया देशयोः रक्षासहयोगानां सम्पर्कानां च दृढीकरणमस्ति। एतस्मिन् अवधौ सेनाप्रमुखः ऑस्ट्रेलिया देशस्य रक्षाबलस्य वरिष्ठनेतृत्वेन सह व्यापकवार्तां कुर्यात्। वार्ताक्रमे प्रशिक्षण संयुक्ताभ्यास क्षमता निर्माणादीनि समेत्य सैन्य क्रियाकलापवर्धने चर्चा जायेत। जनरल पदासीनः उपेन्द्र द्विवेदीवर्यः ऑस्ट्रेलिया देशस्य रक्षा महाविद्यालयस्य कमाण्डर पदासीनेन सह अपि वार्तां कुर्यात्। असौ तत्रैव सम्बद्धाधिकारिणः अपि सम्बोधयेत्। एषा हि यात्रा रक्षा सहयोग संवर्धनार्थं तथा च हिन्द प्रशान्त क्षेत्रे शान्ति स्थिरता सुरक्षादिषु संयुक्तरूपेण योगदानार्थं देशयोः प्रतिबद्धतां परिपुष्णाति इति। केन्द्रीय वित्तमंत्री पदासीना निर्मला सीतारामन वर्या जर्मनी देशस्थिते म्यूनिख नगरे एपीएम टर्मिनल्स इत्येतस्य मुख्य कार्यपालकाधिकारिणा कीथ स्वेड्सन इत्यनेन अमिलत्। वित्तमन्त्रालयस्य सूचनायाः अनुसारं मेलनक्रमे उभाभ्याम् अनतिचिरमेव सम्पन्नायाः भारत यूरोपीय संघमुक्तव्यापारसहमत्याः लाभेषु चर्चा विहिता। एतस्मिन् क्रमे स्वेन्सन इत्यसौ भारतेन सह दीर्घकालिकसम्बन्धानां निवेशस्य च वर्धनेन सह भारते विस्तरस्य इच्छामपि अभिव्यक्तवान्। तत्रैव जर्मनी देशस्य म्यूनिख नगरस्य यात्रायाः अनन्तरं केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन वर्या द्विदिवसीय यात्रायां नॉर्वे देशं प्राप्तवती। वित्तमन्त्रालयस्य अनुसारम् एतस्यां यात्रायां निर्मला सीतारामन वर्या नॉर्वे देशस्य प्रधानमन्त्रिणं वित्तमन्त्रिणं वाणिज्यमन्त्रिणं च सम्मिलेत्। एतेन सहैव वित्तमन्त्रिपदासीना भारतीयैः मुख्यकार्यपालकाधिकारिभिः निवेशकैः च सह गोलमञ्चीये उपवेशने अपि सहभागितां कुर्यात्। केन्द्रीय संसदीय कार्यमंत्री किरेन रिजिजुः अरुणाचल प्रदेशस्य तवांग स्थितस्य खिनुमे मठस्य यात्रां कृतवान्। सः स्वयात्रायाः छायाचित्राणि सामाजिक सञ्जालपटले प्रकाशितवान्। असौ तत्र लिखितवान् यत् अरुणाचल प्रदेशस्य तवांग स्थितस्य खिनुमे मठस्य दर्शनं कृत्वा सर्वेषां कृते शान्तेः सद्भावकल्याणयोः च प्रार्थनाम् अहं कृतवान्। खिनुमे मठस्य प्रमुखेण पद्मश्री विभूषितेन परमपूज्येन 14तमेन थेगत्से रिन्पोचे इत्यनेन सह मेलितुं सौभाग्यं प्राप्तवान्। तस्य ज्ञानं विनयः आध्यात्मिकमार्गदर्शनं च असंख्यभक्तान् प्रेरयति। असौ इतोपि कथितवान् एतादृशेषु पवित्रस्थानेषु व्यतीतानि प्रत्येकं क्षणानि शाश्वताध्यात्मिकरिक्थानां संरक्षणार्थम् अस्माकं संकल्पान् सुदृढान् कुर्वन्ति इति। देशस्य राजधान्याः सुरक्षादायित्वं निभालयत् दिल्ल्यारक्षिबलं 79तमं स्थापनादिवससमारोहं ह्यः सोत्साहम् आचरितवत्। एतस्मिन् अवसरे केन्द्रीय गृहमन्त्री अमितशाहः मुख्यातिथिरूपेण सम्मिलितः जातः। एतस्मिन् अवसरे गृहमन्त्री अमितशाहः अवदत् यत् दिल्ल्यारक्षिबलम् अधिकं सुदृढीकर्तुम् एकीकृतः मुख्यालयः अस्माभिः स्थापितः। एषः च मुख्यालयः मादकद्रव्याणाम् आतङ्कवादस्य च निवारणार्थं केन्द्रविशेषः स्यात्। आज दिल्ली पुलिस को और मजबूत करने के लिए स्पेशल सेल के इंटीग्रेटेड हेडक्वार्टर का ई शिलान्यास यहां पर हुआ है। लगभग 425 करोड़ की लागत से स्पेशल सेल के इंटीग्रेटेड हेडक्वार्टर जो बन रहा है वो देश का सबसे आधुनिक एक प्रकार से नारकोटिक्स और आतंकवाद को निपटने का सेंटर बनेगा। अत्याधुनिक इंडोर फायरिंग रेंज, वॉर रूम, साइबर लैब, प्रशिक्षण हॉल और कई प्रकार के
आधुनिक उपकरणों से ये हेडक्वार्टर लैस होगा। केन्द्रीय माध्यमिक शिक्षा परिषदः दशमी द्वादशी कक्ष्ययोः परीक्षाः अद्य प्रभृति समारभन्ते। देशे 15,000 परीक्षाकेन्द्राणि एतदर्थं संकल्पितानि सन्ति। एतेषु केन्द्रेषु 46 लक्षाधिकाः छात्राः परीक्षां लिखेयुः। प्रथमे दिने तावत् अद्य दशम्याः छात्राणां गणितविषयस्य परीक्षा भवेत्। द्वादश्याः च कक्ष्यायाः विद्यार्थिनः बायोटेक्नोलॉजी, एंटरप्रेन्योरशिप इत्येतान् विषयान् समेत्य 4 विषयाणां परीक्षां लिखेयुः। परिषदा तावत् स्पष्टः निर्देशः प्रदत्तः यत् प्रातः 10 वादनात् परं कस्यामपि स्थित्यां परीक्षाकेन्द्रे छात्राणां प्रवेशः न भवेत् इति। तावत् बांग्लादेशार्थम् अद्य विशिष्टः हि दिवसः अस्ति। बांग्लादेशे तारिक रहमान इत्यसौ अद्य शपथग्रहणं कुर्यात्। बांग्लादेशस्य नूतन प्रधानमन्त्रीरूपेण असौ शपथवचनम् अद्य स्वीकुर्यात्। भारतपक्षतया च एतस्मिन् समारोहे लोकसभाध्यक्षः ओम बिड़ला इत्यसौ सम्मिलितः भवेत्। तावत् वार्ता अधुना क्रीडायाः। रोमाञ्चयुता T20 वर्ल्ड कप इत्याख्या हि प्रतियोगिता अधुना अभवत्। जिम्बाब्वे दलस्य पार्श्वे इतिहाससंरचनस्य अवसरः अस्ति। ऑस्ट्रेलियादलं तावत् अद्य ऑस्ट्रेलियादलं पराजित्य आयर्लैंड दलेन सह एतद्दलम् अधुना स्पर्धेत। तावत् प्रथमवारं सुपर 8 इत्येतस्मिन् हि वर्गे जिम्बाब्वे दलं स्थानं प्राप्नुयात् इति अवधातव्यः विषयः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।